दृष्टं देवयजन। ॐ मधुवातेति मन्त्रस्य गौतम ऋषिः गायत्री छन्दाः विश्वदेवा देवता मध्वाभिमन्त्रण विनियोगः। माधिन्ना सन्दोषदेः तमङ्गैत्यसमन्त्रस्याः गौतम ऋषिः प्रत्या बृहति छन्दाः मेध्यं देवते खण्डाभिमन्त्रण विनियोगः। ॐ तमङ्गप्रसगंसिसो देवस्य विश्वमर्तनत्तधर्णे मघवर्णस्ते मर्डितेन्द्र ब्रवीमिते वचः। ॐ नमो नारायणाय नमो नारायणाय नमो नारायणाय नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्। ॐ नमः शिवाय नमः शिवाय ॐ नमः शिवाय तत्पुरुषाय विद्महे महादेवा। ॐ ॐ आं ब्रह्मणे नमः हं ब्रह्मणे नमः हं ब्रह्मणे नमः हं वेदगर्भाय विद्महे चतुर्मुखाय धीमहि तन्नो ब्रह्मा प्रचोदयात्। हरिः ॐ। द्वादशाक्षर वासुदेव मन्त्रस्याः प्रजापति ऋषिः गायत्री छन्दाः वासुदेव परमात्मा देवता सप्तधान्याभिमन्त्रण विनियोगः। ॐ नमो भगवते वासुदेवाय ॐ नमो भगवते वासुदेवाय। वन्देऽहं हीनकर्मः तव चरणकृतो वित्तबद्धो प्रदिपितो ध्यानं ज्ञानं च नास्ति तव चरणसेवा वर्तये मजाले पतति मम सदा प्रार्थयेत दीनबन्धो त्राहि त्राहि तमेव तव पदशरणः वासुदेव स्मरामि। ॐ पाताळ नृसिंहमन्त्रस्याः नारद ऋषिः अत्यनुष्टुप्छन्दाः घोरविकट नृसिंहो देवताः नभो बीजं हुं वट्सगते सर्वापद विनाशन पूर्वक सप्तधान्य वपनार्थ्यभिमन्त्रण विनियोगाः। ॐ पाताले चन्तरिक्षे दशदिग गगने सर्वशैले समुद्रे भस्मे काष्ठे च लौहे क्षितिजलपवने स्थावरे जङ्गमे वा दक्षे सर्वौषधीनाम् असुरसुरपुरे पुष्पमध्ये कुशाग्रे।